शिवमानसपूजा रत्नैकल्पितमासनं हिमजले स्नानं च दिव्याम्बरं नानारत्नविभूषितं मृगमदा मोदाङ्कितं चन्दनं जातीचम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते हृत्कल्पितं गृह्यताम् सौवर्णे नवरत्तखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकम् शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलम् वीणाभेर्मृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गं प्रणतिस्तुतिर्बहुविधा ये तत्समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजां प्रभो। आत्मा त्वं गिरिजामतिः सहचरा प्राणा शरीरं गिहं पूजा ते विषयोपभोगरचना निद्रासमाधिस्थितिः सञ्चारः प्रदयो प्रदक्षिणविधि स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भोतवाराधनं कर्म करोमि तत्तदखिलं शम्भोतवाराधनं करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधम् बेहितम बेहितम वा सर्वमे तच्छमस्व जय जय करुणाधे श्री महादेव संभो जय जय करुणाधे श्री महादेव संभो श्री विरचिता शिव पूजा श्रीशिवार्पणमस्तु